इत्यः वदन्ति नाम अनित्यसेतव्यवहारविधः वदन्ति केते इत्युक्ते उच्यते अदन्तम् अदन्तम् एवं रूदन्तम् रूताञ्च वृङ्गुरुवौ ष्विडिङ् इवन्नेष्वथ शीं श्रियावपि गुणस्थम् ऊदन्तम् उदाञ्च वृष्टुवौ श्रुवौ तथोर्णवतिम् अथो युजुक्ष्णवः इति स्वरान्ता निपुणं समुच्चिताः इति स्वरान्ता निपुणं समुच्चिताः एतावत्पर्यन्तं निपुणं कौशल्यपुरस्सरं समुच्चिताः उक्ताः कः उक्ताः एते सर्वे सेटः इति उक्ताः अदन्तं सेटः इति नाम वदन्ति एवं रूदन्तं च सेटः इति वदन्ति ऋताञ्च ऋताञ्च इत्युक्ते ह्रस्वऋकारान्त विषये प्रथमं रूतम् इत्यत्र दीर्घऋकारान्तः सर्वोऽपि धातुः सेट् इत्युक्तं तदनन्तरं ऋताञ्च वृङ्गुः ह्रस्वऋकारान्तानां मध्ये वृङ्गु वृञ्चित्येतौ धातुः एवं श्रीधातुः ईकारान्त धातूनां विचारः क्रियते श्रीधातुः धातुः इधातुः एवं शीं धातुः श्री धातुः एते सर्वेपि पुनः सेटः धातवः एवं ऊदन्तः सर्वोऽपि धातुः सेट् धातुः अनन्तरं उदन्तधातुः धातुः स्नुधातुः सुधातुः एवं ऊर्ध्वधातुः युधातुः लुधातुः क्षुधातुः एते सर्वेपि पुनः सेटः धातवः इति स्वरान्तः सेटः धातवः इति धातुव्यवहारः प्रदर्शितः उत्तरतया सर्वोऽपि स्वरान्तधातुः अनित्य भवति परन्तु एतान् वर्जयित्वा इति कारिकायाः अर्थः अनन्तरं हलन्तान् ततो हलन्तानपि सम्यक् निबोधत अग्रे हलन्तः वक्ष्यते तानपि किञ्चित् जानन्तु इति उच्यते इदानीं पूर्वोक्तविचारस्य विवरणं तत्र क्रियते द्वये एव धातवः द्विप्रकाराः एव भवन्ति स्वरान्ताः व्यञ्जनान्ताश्च तत्र सर्वे स्वरान्ताः एकाचः अनुदात्तः औत्सर्जिक नियमः सर्वे स्वरान्ताः एकाचः अनुदात्तः एकाचः सर्वेपि अजन्तः एकाचः सर्वेपि अनुदात्तः औत्सर्जिक नियमः तदनन्तरम् अपवादः अदन्तादि वर्जयित्वा अदन्तादयः के इति पूर्णम् तस्य उदाहरणानि प्रदर्शयन्ति दाता नेता चेता स्तोता कर्ता हर्ता ये इमे सर्वे तत्र न पठिताः अदन्ताः सेटः इत्युक्तम् आदन्तः अनितः इति लभ्यते दाताः आदन्तः अतः एवं दाता इति इदागमो भवति अनन्तरं नी धातुः दीर्घ ईकारान्त धातुषु नी धातुः नास्ति अतः नेता इत्यत्र इदागमो नास्ति चेता इत्यत्र इकारान्त धातुविषये चिधातुः नास्ति अतः अत्रापि इदागमो नास्ति स्तोता कर्ता हर्ता इत्यत्र सर्वत्रापि इमे तत्र न पठिताः इति कृत्वा ऋताञ्च इति ऋकारान्तानां सर्वेषां ग्रहणं नास्ति केवलं वृङ्गुः इति द्वयोरेव नाम ग्रहणमस्ति इति कृत्वा तावेव सेटः इतरे सर्वे अनितः इति कृत्वा सूत्राणि इदागमो नास्ति अदन्तादयः उदात्ताः अतः आवधिष्ठा इत्यस्य उदाहरणं दत्तम् आवधिष्ठा अदन्तः कीदृशः अदन्तः इत्युक्ते आदेशः अदन्तः इत्यतः अनुधातुः धातुः अदन्तत्वमेव नास्ति आदेशः अयम् आदेशः उपदेशं स्वीकृत्य अयम् अदन्तः भवति इति कृत्वा अत्र इडागमो भवति अत्र निषेधः नास्ति एवं रूदन्तः अपि एव भवति तरिता विकल्पः दत्तवन्तः एवं नाम ऋतां मध्ये ह्रस्वऋकारविषये तावत् सेटः
अतः निर्वरिता निर्वरिता अत्रापि इदानीं विकल्पः तेन प्राप्त तथा प्रवरिता प्रवरीता वृन्धातु वृन्धातु विषये एवं षडीं इं वर्णेष्वथ शीं क्रियावपि श्रीधातुः एवं दीं धातुः इत्येते सर्वे धातवः धातु सर्वत्र इडागमः अस्ति वैता उद्दयिता दयिता श्रयिता इत्यत्र इडागमः अस्ति गुणस्थं मूदन्तं ललिता फलिता मूदन्तधातुः क्षम्यतां गणस्थं मूदन्तं मूदन्तधातूनां विषये गणे ये धातवः भविताः ते सर्वेपि मूदन्ताः धातवः सेट एव अतः अत्र ललिता इत्यत्र इडागमः अस्ति फलिता इत्यत्रापि इडागमः अस्ति भूतांच ऋस्वौ क्षुवन् तपोर्णोति मथो युक्ष्णवः भूतान् ह्रस्वकारान्तानां विषये इदानीं पूर्वं कारिका व्याख्याता इदानीं तस्य कारिकायां विद्यमान अस्याः पङ्क्तेः अर्थः उच्यते इदानीं उदन्तधातूनां मध्ये अत्रोक्ताः धातवः एकाचः सेकः इत्युक्तम् अतः रुधातुः अत्र रु अस्ति इति कृत्वा अयं सेक् भवति रुधातुरपि अत्र अस्ति इति कृत्वा प्रश्नलिता स्नुधातुरपि अस्ति इति कृत्वा क्षमिता अनन्तरं प्रायः ऊर्ध्वधातुः अस्ति इति कृत्वा अत्र प्रोन्नलिता प्रायः ऊर्ध्वधातुः अत्रापि इडागमः अस्ति इदानीं अस्य प्रायश्चित्तपूर्वक ऊर्ध्वधातोः उदाहरणं दत्त्वा इदानीम् अस्य विचारः क्रियते यतः अत्र किमुक्तम् अत्र एकाचः धातवः इत्युक्तं परन्तु ऊर्ध्वधातुः एकाचेव नास्ति ऊर्ध्वधातुः एकाचेव नास्ति एकाचधातुषु अस्य ग्रहणं कथं किमर्थं वा कर्तुं शक्यते इति कश्चन प्रश्नः अतः एतत् सम्बद्धं वाक्यम् अत्र ऊर्णु तत्र धातुपाठे ऊर्णिञ् आच्छादने इति धातुः अस्ति ऊर्णिञ् चवकपञ्चमवर्णः अस्ति अन्ते अतः अत्र ऊर्णिञ् इति अनुबन्धलोपानां व्यक्तः ऊर्णिञ् इत्यत्र अनुबन्धः ञकारः चवकपञ्चमवर्णः सः लुप्यते तर्हि सः नाम वर्णग्रहणे जातिग्रहणमिति पक्षम् अनाश्रित्य उच्यते तर्हि द्व्यच्कः एव प्रायः गतकक्षायां यद् दृष्टम् अस्माभिः वर्णग्रहणे जातिग्रहणमिति कश्चन औत्सर्गिकः न्यायः अङ्गीकृतः यदि सः न्यायः अङ्गीक्रियते तर्हि अयम् एकादेव धातुः परन्तु सः न्यायः औत्सर्गिकः इति कृत्वा तम् अनाश्रित्य अत्र विचारः प्रवर्तते अत्र ऊर्णिञ् इति धातुः अनेकाच् अस्ति खलु तस्य अत्र एकाक्षुपादः किमर्थः इति प्रश्नः इदानीं तं प्रश्नं बुद्धौ कृत्वा अत्र साधनीभूतं किञ्चित् वाक्यम् अत्र अवतारयन्ति एते वाच्यः ऊर्णोः रुवद्भावो यन्ति सिद्धिः प्रयोजनम् ऊर्णोः रुवद्भावो वाच्यः ऊर्णोः नाम ऊर्णिञ् इत्यस्य धातोः रुवद्भावो वक्तव्यः नाम नु इत्यादेशो भवति इति वक्तव्यम् रुवद्भावः नाम नु इत्यादेशो भवति इति कण्ठतः नोक्तम् ऊर्णिञ् धातोः नु भवति इति कण्ठतः नोक्तम् परन्तु ऊर्णिञ् धातोः नु सादृश्यं भवति नु सादृश्यं भवति नाम नु इत्यत्र यः धर्मः सः धर्मः ऊर्णिञ् इत्यत्रापि भवति नुः इत्यत्र कः धर्मः अस्ति इत्युक्ते हलादित्वधर्मः अस्ति एवम् एकात्वधर्मः अस्ति इदमुभयमपि ऊर्ण्यः अपि भवति इति रुवद्भावो वाच्यः रुवद्भावः इदानीं एकं
अथवा गोतो नित्यचेदं सूत्रमस्ति तत्र सर्वत्रापि किं भविष्यति इत्युक्ते प्रोष्टुः तृज्वत् भवति प्रोष्टुः इत्युक्ते उकारान्त प्रोष्टुशब्दः ह्रस्व उकारान्त प्रोष्टुशब्दः कथं भवति तृज्वत् भवति ह्रस्व उकारान्त प्रोष्टुशब्दः तृज्वत् भवति इत्युक्ते किम् तृज्वत् नाम तृचि इव तृज्वत् ततो तस्यैव इत्यादि सूत्रेण वति प्रत्ययः तृचि इव तृज्वत् अथवा तृच इव तृज्वत् कथमपि उभयमपि वक्तुं शक्यते तृचि इव तृज्वत् तृच इव तृज्वत् इदानीं सः अर्थः स्वीक्रियते तर्हि कथं लभ्यते तृच् प्रत्यये सति यः धर्मः भवति सः धर्मः अत्र प्रोष्टु इत्यत्र आरोप्यते तत्सदृशधर्मः भवति प्रोष्टु इत्यस्य तस्वोकारान्तस्य तृच् प्रत्ययान्तस्य यः धर्मः तत्सदृशधर्मः भवति अतः सः प्रोष्टुशब्दः यद्यपि ऋकारान्तः परन्तु ऋकारान्तः सम्पद्यते इति लभ्यते कुतः तृज्वत् भवति नाम तृच्प्रत्यये सदृशः भवति इत्युक्ते किं इदानीं तृच्प्रत्यये सदृशः प्रोष्टुशब्दः कथञ्चिदपि न भवति तृच्प्रत्ययः अन्यः तृचि इव तृज्वत् इति वदामः तर्हि तृच् प्रत्ययः यस्य भवति सः उदाहरणार्थं कर्तृशब्दः धातुः तृच् प्रत्ययः कर्तृ इति प्रातिपदिकं सम्पन्नं कर्तृ इति प्रातिपदिकम् इदानीं तृज्वत् नाम तृच् नाम किं तृच् नाम प्रत्ययः इदानीं तृच् तदन्तप्रातिपदिकम् इत्युक्ते कर्तृ इति प्रातिपदिकम् इदानीं तद्वत् भवति कर्तृ इतिवत् भवति कः भवति प्रोष्टु इति कर्तृवत् भवति प्रोष्टु इति कर्तृवत् भवति नाम प्रोष्टु इति कर्तृवत् भवति इत्युक्ते किं कर्तृ इत्यत्र वर्णानुपूर्वे सर्वात्मना विलक्षणः ककार रेफादिवर्णाः तत्र सन्ति इदानीं तृज्वत् प्रोष्टुः इत्यत्र ककार रेफादिवर्णः अत्र विलक्षणक्रमेण सन्ति इदानीं सः एतत् नाम अयं तत्सदृशः भवति इत्युक्ते उभयोः वर्णानुपूर्व्या सर्वात्मना भेदात् नाम तस्य यः धर्मः अत्र कथञ्चिदपि न भवति कथञ्चिदपि भवितुमपि न शक्यते परन्तु कथञ्चित् आपाततः भेदं स्वीकृत्य अस्माभिः अङ्गीकर्तव्यं भवति उभावपि भिन्नो कर्तृ इति तृजन्तम् अन्यत् कर्तृ इत्यत्र कश्चन वर्णानुकूलविशेषः अस्ति सः वर्णानुकूलविशेषः प्रोष्टु इत्यत्र कथञ्चिदपि नास्ति ककार अकार रेफ ककार ऋकाराः तत्र सन्ति इदानीं प्रोष्टु इत्यत्र ककार रेफ ओकारादिवर्णाः अत्र सन्ति अतः कथञ्चित् उभयोः नाम सादृश्यमेव नास्ति परन्तु तृज्वत् इति सूत्रमस्ति इति कृत्वा एवं कथनेन कथञ्चित् वर्णक्रमभेदः अस्ति चेदपि अयं भेदः अङ्गीक्रियते तथा तत्र प्रयोजनमित्युक्ते ऋकारान्त प्रक्रिया प्रयोजनं तत्र गुणः अनङ्गादेशः एवं बहूनि कार्याणि इदानीं प्रोष्टार रूपद्वयमपि विभाषा द्वितीयादिष्वचि इत्यादि पुनः भेदः अतः प्रोष्टुशब्दः यदि सर्वात्मना अयं ऋकारान्तः एव अभिमतः तर्हि अयं प्रक्रिया नाम व्युत्पत्त्यात्मकमेव अस्माभिः वक्तुं शक्यते
परन्तु उभयमपि अस्ति इति कृत्वा उकारान्तकमपि आरब्धम् एवं तस्य उकारान्तत्वम् एवं आपादनेन साधितम् एवं प्रकृत्या किं जातं प्रकृतेः भूर्नु इति स्थाने धातुः तस्य नुवद्भावः भूर्नु इति अन्यः सर्वात्मना भिन्नः नु इति च सर्वात्मना भिन्नः सर्वात्मना भिन्नः इत्युक्ते नु इत्यत्र कश्चन अंशः नु इति भवति परन्तु उभयोः भेदस्तु अस्ति अत्र नुवद्भावः उच्यते इति कृत्वा नु इत्यस्य ये धर्माः तत्सदृशधर्माः भूर्नु इत्यत्र भवन्ति इति ज्ञातव्यम् नु इत्यत्र के धर्माः सन्ति नु इत्यत्र अलादित्वधर्मः एकः एवं एकात्वधर्मः एकः एवञ्च इदमुभयमपि भूर्नु इत्यत्र तत्र साधितम् एतदेव प्रयोजनम् तथा नोच्यते वक्तुं शक्यते परन्तु तथा काण्डतः नोच्यते काण्डतः किमुच्यते भूर्णोः नुवद्भावो भवति इति उच्यते भूर्णोः नुवद्भावः भूर्णोः नुवद्भावः नाम नौ इव नुवत् इति वक्तव्यं नौ इव नुवत् यदि नु इति धातुः भवति तर्हि तस्य ये धर्माः तत्सदृशधर्माः भूर्नु इत्यत्र सन्ति वस्तुतः नु धातुः अस्ति नुवद्भावः इत्युक्ते एवमपि वक्तुं शक्नुमः नु धातुः नुस्तुतौ नौति इत्यादि रूपाणि सन्ति इदानीं नुवद्भावः इत्युक्ते नौति सादृश्यम् अत्र आदिश्यते इत्यपि वक्तुं शक्यते नौति सादृश्यम् अत्र आदिश्यते इत्यपि वक्तुं शक्यते परन्तु व्याख्यानेषु एवंविधविचारः मया न दृष्टः नुवद्भावः इत्युक्ते नौविव नुवत् तत्तु लभ्यते तत्र तस्यैव इत्यनेन तेन तुल्यं क्रिया चेत् गतिः तत्र तस्यैव इत्युक्ते इदानीं तत्र तस्यैव इति सङ्गच्छते इदानीं नौ इव इति यदा उच्यते नौ नाम कस्मिन् इत्युक्ते नुस्तुतौ इति धातुं स्वीकुर्मः तत्र चिन्ता नास्ति नुस्तुतौ इति धातुः स्वीक्रियते तर्हि नुस्तुतौ इति इत्यत्र धातौ ये धर्माः तत्सदृशधर्माः भूर्निङ् इत्यस्यापि भवन्ति इति उच्यते नुस्तुत इत्यस्य कः धर्मः अस्ति इत्युक्ते एकास्त्वधर्मः एकः एवं हालादित्वधर्मश्च अपरः इदम् उभयम् तदेव आदौ तद् विचारितम् वपिभिः किञ्चित् विलम्बेन आगतं तस्य स्पर्शः कृतः नु इत्यत्र नाम उगन्तत्वमस्ति इति कृत्वा अत्र एकास्तनिषेधप्रसङ्गः नास्ति परन्तु अग्रिमसूत्रे तत्र पुनः विचारः अस्ति एकाचः अस्ति वा न वा इति तत्र संशयः तत्र विचारः अस्ति एव तस्य कारणं किम् इत्यादि किमपि पुनः अस्ति एवं पुनः तस्मिन् सूत्रे वस्तुतः पश्यामः न वा न ज्ञायते यतः तत् सूत्रं सर्वात्मना इतोपि बहिर्भूतमस्ति एवञ्च अत्र किं प्रकृते किं जातम् इत्युक्ते वाच्यः ऊर्णोः नुवद्भावः यः प्रसिद्धिः प्रयोजनं ऊर्णोः नुवद्भावः वाच्यः ऊर्णोः ऊर्णी धातोः नुवद्भावः वाच्यः किं प्रयोजनम् इत्युक्ते यङ् प्रसिद्धिः प्रसिद्धिः इत्यत्र प्रपदेन पुनः आमः अभावश्च इति चिन्तनीयम् वाच्य ऊर्णोः नुवद्भावो यङ् प्रसिद्धिः प्रयोजनम् इत्यादिदेशात् एकाच्त्वं ऊर्णोतेरस्ति इति उदात्तः उपदिश्यते एकाच्त्वं ऊर्णोतेरस्ति इति उदात्तः उपदिश्यते
దాన్ని పట్టుకోవాలి కదా నువ్వు. अनुदातः नास्ति भूमिः आच्छादने तत्र उदात्तः एव अस्ति तदेव खलु कक्षायां नाम गतकक्षायां किम् अस्माभिः दृष्टं भूमि इत्यत्र नुधातुः ऊर्ध्वधातुः नु इत्यादेशः अस्ति चेदपि अयम् एकाच् सम्भवति इति कृत्वा एकाचप्रदेशे अन्धात्तात् इत्यनेन अत्र निषेधो भवति वा इत्युक्ते न भवति। किमर्थं न भवति इत्युक्ते अस्य अनुदात्तत्वेन उपदेशात् अनुदात्तत्वेन उपदेशाभावात् तदेव गतकक्षायां दृष्टं। भूमिः इत्यस्य एकः धर्मः अतिदेशात् प्राप्यते। एकाचप्रदेशे अन्धात्तात् इत्यत्र अन्धात्तत्वम् एकाच्त्वं च उभयमप्यपेक्षितं। यः धातुः एकाच् वर्तते एवम् अन्धात्तत्वधर्मांश्च अस्ति तस्मात् धातोः परस्य वलाद्यार्थस्य इडागमो न भवति इत्यतः प्रकृते भूमि इति धातुः यद्यपि अनेकाच् परन्तु वार्तिकेन तस्य एकाच्त्वं साध्यते। वार्तिकेन एकाच्त्वं साध्यते इति कृत्वा इदानीम् अस्मात् धातोः परस्य आर्धधातुकप्रत्ययस्य निषेधो भवति वा न वा इत्युक्ते न भवति। किमर्थं न भवति इत्युक्ते अस्य अनुदात्तत्वेन अपाठात्। इदं गतकक्षायां दृष्टं तस्य पुनः अत्र काशिकामूले विवरणमस्ति। ऊर्णोतेः किमस्ति एकात्वं यूर्णोतेः अस्ति इति उदात्तः उपदिश्यते। एकात्वम् अनेन वार्तिकेन सिद्ध्यति इति कृत्वा यदि अस्मिन् नाम सूत्रे इदं वाक्यम् अङ्गीक्रियते तदा ऊर्णिनि धातुः एकाच् भवति इति कृत्वा तस्मात् परस्य आर्धातुकप्रत्ययस्य इडागमः नैव प्रवर्तेत। अतः अत्र किं कर्तव्यम् अभूत् इत्युक्ते सूत्रकाराणाम् अस्य उदात्तत्वपाठः कर्तव्यः अभूत्। उदात्तत्वपाठः कृतः इति कृत्वा अत्र प्रोर्णभिता इत्यत्र इडागमः अस्ति, निषेधो नास्ति। तदनन्तरं यविता नविता क्ष्णविता सर्वत्रापि युधातुः नुधातुः क्ष्णुधातुः सर्वत्रापि इडागमः अस्ति। उदन्तानां मध्ये एते एव सेटः इत्युक्तत्वात् एतेषां सर्वेषाम् इडागमः सिद्ध्यति। एतावत्पर्यन्तं स्वरान्ताः धातवः विवेचिताः। इमे अत्रोक्ताः सर्वे एव सेटः धातवः एतद् भिन्नाः सर्वेपि अनितः धातवः इति स्वरान्तधातूनां व्यवस्था कल्पिता। अनन्तरं हलन्तानां विषये विवेकः आरभ्यते। ततः हलन्तानपि सन्निबोधत सम्यक् जानीत। इतः परं हलन्तधातूनां विषये सेदनिक् व्यवस्था उच्यते तत् सम्यक् जानीत इति आशयः। एतावत्पर्यन्तं स्पष्टं खलु? केषामपि प्रश्नः अस्ति वा? अस्माभिः केवलं काशिकामूलमेव दृश्यते इदानीम् अन्यत् न। अस्मिन् सूत्रे काशिकायामेव अत्यधिकमस्ति। सर्वत्रापि अस्ति। उत्तमतया काशिकायां सम्यक् विवरणं दत्तं। इतः परं हलन्तानां विषये आरब्धः क्रियते। तत्र शक् इति ककारान्तधातुः अत्र आरभ्यते। शकिस्तु कान्तेष्वनिट् इत्येक इष्यते। कान्तेषु ककारान्तेषु अनिट् शकिः अनिट् एकः एव इष्यते। एकः शकिरेव अनित्वेन इष्यते। शक् धातुं विना शक्ल शक्तौ इति धातुं विना सर्वेपि कान्तधातवः सर्वेपि सेटः एव। अयमेक एव धातुः अनिट् धातुः। कान्तविषये सम्पन्नम्। अनन्तरं घसिश्च सान्तेषु वसि प्रसारणी। अनन्तरं सान्तविषये गम्यते। क्रमः नैव दृश्यते। ककारानन्तरं खकारः आगच्छेत् इत्यादिकं नास्ति। अत्र क्रमशः सौकर्यं स्वीकृत्य उच्यते। कान्तेषु एकः एव धातुः अनिट् सम्पन्नः। अनन्तरं सान्तविषये कथमस्ति इत्युक्ते घसिः घस्लु धातुः इति। सः एकः एवमेव वसिः प्रसारणी वसुधातुः धातुपाते
बहुत्र अस्ति चेदपि तत्र सम्प्रसारणयोग्यवान् धातुरेव अनिट् भवति। सम्प्रसारण अभाववान् धातुः सेट् भवति। घसिस्तु घसिश्च सान्तेषु सान्तानां विषये घसिश्च घसिधातुश्च अनिट् भवति। घसिधातुः इत्युक्ते घसलु आदने इति धातुः अङ्गीकृतः अदे अधो अधिधातुः घस्लादेशः अस्ति इति सूत्राणि सन्ति। अदे घस्लु इत्यादि सूत्राणि सन्ति, परन्तु घस्लु धातुरपि पृथक् अङ्गीकृतः। घस्लु धातुः सः अनिट् भवति सान्तेषु। एवमेव वसुधातुः वस आच्छादने वसुनिवासे इत्यादि धातवः अग्रे अत्रैव काष्ठमूले आगच्छन्ति। घसिः प्रकृत्यन्तरमस्ति। घस्ता घसिः प्रकृत्यन्तरम् इत्युक्ते अधिधातोः आदेशं विना अन्या प्रकृतिरस्ति, अतः तत्र इडागमो न भवति, घस्ता इत्येव भवति। वसिः प्रसारणी वस्ता प्रसारणी इति किं वसिता वस्त्राणां वसनिवास इत्यस्य यजादित्वात् सम्प्रसारणं विहितं, न तु वस आच्छादने इत्यस्य। वस आच्छादने वसनिवासे इति धातुद्वयमस्ति। इदानीं प्रसारणी इत्युक्तत्वात् प्रसारणमस्य अस्ति इति प्रसारणी, अतः सम्प्रसारणयोग्यः यः धातुः सः अनिट् भवति। अतः वस्ता इति रूपं। तेन किं वस्ता वस्त्राणां वस्ता वस्त्राणां क्षम्यतां वस्ता वसिता वस्त्राणि प्रसारणी इति किं वसिता वस्त्राणां वसिता तत्र इडागमः अस्ति वस्त्राणां वसिता। तत्र विवरणं क्रियते वसनिवास इत्यस्य यजादित्वात् सम्प्रसारणं विहितं। वसनिवास इति धातुः यजादिगणे पठितः, अतः तत्र तस्य धातोः वचस्सु यजादीनां इति इत्यनेन सम्प्रसारणं विहितम्। अतः तस्य धातोः सम्प्रसारणमस्ति इति कृत्वा सः धातुः अनिच्च भवति। वस आच्छादने इति धातुस्तु यजादौ नास्ति इति कृत्वा सः सम्प्रसारणी धातुः न भवति, अतः तस्य इडागमनिषेधोऽपि नास्ति, अतः वसिता इति च भवति। लभिस्तु भान्तेष्वथ मैथुने यभिस्ततस्तृतीयो लभिरेव नेतरे। अनन्तरं भान्तधातूनां विषये उच्यते। प्रथमं कान्तेषु एकः, सान्तेषु द्वौ, इदानीं त्रयाणां विषये उच्यते। भान्तेषु त्रयः धातवः अनिटः। त्रयः धातवः भान्तेषु अनिटः। रभधातुः, यभधातुः, लभधातुः। रभधातुः भान्तेषु रभिस्तु यभिस्तु मैथुने तृतीयो लभिरेव नेतरे। इतरे धातवः भान्तेषु अनितो न भवन्ति। इमे त्रयः एव धातवः अनितो भवन्ति। आरब्धा यब्धा लब्धा। आरब्धा इत्यत्र लब्धातुः, यब्धा इत्यत्र यब्धातुः, लब्धा इत्यत्र लब्धातुः। इमे सर्वे अनितः इति कृत्वा इडागमो नास्ति। अनन्तरं नाम अग्रे गम्यते मकारान्तानां नाम अनुनासिकान्तानां विषये वर्तते। यदि यमन्ते अत्र काशिकामूले कश्चन भेदः। यमिश्च यमन्ते इति पुस्तके एकत्र यकारः इति नाम अन्तस्थवर्ण यकारः क्वचित् अस्ति। अयम् अन्तस्थवर्णः नास्ति, चवर्गपञ्चमवर्णः इति अन्यत्र अस्ति। ञमन्तेषु इति भवितव्यम्। ञमन्तेषु इत्युक्ते अनुनासिकान्तेषु धातुषु इति अर्थः। स्पष्टं वा? क्वचित् यमन्तेषु इति यम प्रत्याहारः स्वीकृतः, क्वचित् ञम् इति ञम प्रत्याहारः स्वीकृतः। ञम प्रत्याहारः स्वीक्रियते तर्हि केवलम् अनुनासिकवर्णाः भवन्ति, ञमगणना। तर्हि यम् इति स्वीक्रियते तर्हि हयवरल इत्यपि पुनः तत्र अन्तर्भवति, अन्तस्थाश्च अन्तर्भवन्ति।
यमन्तेषु यमन्तेषु इत्यत्र यमिः यमन्तेषु यमन्तेषु इत्यत्र पाठभेदः क्वचित् पुस्तकेषु यमन्तेषु इति अन्तस्थवर्ण आदिप्रत्याहारः अस्ति क्वचित् पुस्तकेषु चलकपञ्चमवर्णादिप्रत्याहारः अस्ति इदानीं चलकपञ्चमवर्णप्रत्याहारः एव अत्र अभिमतः यतः अग्रे धातवः तादृशाः सन्ति अनुधातुः मनुधातुः नमुधातुः ये धातवः सर्वेपि पञ्चमवर्णाः इति कृत्वा ते अन्तर्भवन्ति यम् इति प्रत्याहारः स्वीक्रियते अत्र यकारान्तधातुः कोऽपि नास्ति वकारान्तधातुः नास्ति इति कृत्वा अत्र यम् प्रत्याहारः स्वीकर्तुं न शक्यते यमन्तेषु ञमन्तेषु धातुषु विषये यमिः अनिदेक इष्यते यम् इति यम् धातुः एकः अनित् रमिः रमिश्च रमुधातुश्च अनित् एवं शनि पठ्यते मनिः मनिः नाम शनि मनिः शनि पठ्यते मनुधातुः अनित् भवति कुत्र इत्युक्ते दैवादिकः मनुधातुः अनित् भवति शनि इति दिवादौ विकरणप्रत्ययः इति कृत्वा दिवादिविकरणप्रत्ययं लभमानः मनुधातुः अनित् भवति अनन्तरं नविश्च चतुर्थो हनिरेव पञ्चमी गमिश्च षष्ठः प्रतिषेधवाचिनाम् एते सर्वेपि इटं न लभन्ते यमधातुः एकः अनन्तरं रमधातुः द्वितीयः मनुधातुः तृतीयः नमधातुः चतुर्थः अनुधातुः पञ्चमः गमधातुः षष्ठः एते षड्धातवः प्रतिषेधवाचिनः भवन्ति नाम प्रतिषेधं वदन्ति प्रतिषेधं लभन्ते जातयः एते सर्वेपि इडार्थं नैव लभन्ते तत्र मनुधातुः विशेषः मनुधातुः धातुपाठे बहुत्र अस्ति चेदपि दैवादिकः मनुधातुरेव अनित् भवति अन्ये मनुधातवः सेटः भवन्ति एतावत्पर्यन्तं स्पष्टं खलु केषां प्रश्नः अस्ति वा तस्य उदाहरणानि अत्र उच्यन्ते यन्ता रन्ता मन्ता शनि इति किं मनुतेः मनिता मनुते इत्यत्र दैवादिकः नास्ति इति कृत्वा तत्र मनिता इति जातम् अनन्तरं नन्ता हन्ता गन्ता सर्वत्रापि विरामः नास्ति अनन्तरं हकारान्तधातूनां विचारः क्रियते मिहि तिरोहति बहिर्नहिस्तु षष्ठो दुहतिस्तथा लिवः इमे अनितः अष्टाभिः मुक्तसंशयाः गणेषु हान्ताः प्रविश्य कीर्तिताः प्रतिभज्य कीर्तिताः अत्र हकारान्ताः अष्टौ धातवः पठिताः इमे अष्टौ धातवः अनितः धातवः मुक्तसंशयाः संशयं विना इमे अनित एव भवन्ति किमर्थं संशयं विना इत्युच्यते इति अग्रे उच्यते दोग्ध उदाहरणानि प्रत्येकं दीयते दोग्ध देग्ध दोग्ध मेढ आरोढ वोढ नग्ध दग्ध लेढ उदाहरणानि अष्टौ इदानीं मुक्तसंशयाः इति किं संशयं विना इमे अनितः इत्येव किमर्थम् इत्युक्ते इमे संशयं विना अनितः परन्तु इतरेषां विषये इतरेषां हकारान्तानां विषये संशयः अस्ति ते ससंशयाः अनितः इत्यर्थः इमे मुक्तसंशयाः अनितः एतान् विना अन्ये अमुक्तसंशयाः अनितः नाम संशयसहिताः अनितः संशयसहिताः के ते धातवः इत्युक्ते तत्र विवरणं क्रियते तन्त्रान्तरे चत्वारो अपरे पठ्यन्ते व्याकरणान्तरे इमान् अष्टौ धातून् विहाय अन्यानपि धातून् केचन पठन्ति अतः संशयः नाम अकारान्तेषु एतान् विनापि अन्यान् चतुरः धातून् अनित्वेन पठन्ति मन्यन्ते
अत्र तथा न इति कृत्वा पुनः तत्र सेडनि व्यवस्थायां संशयः अस्ति। एते धातवः इत्युक्ते सहि मुहि विहि लुहयः इमे धातवः चत्वारः। सहि मुहि रिहि लुहयः तत्र सहेः विकल्पः तकारादौ लुहिरपि राधौ पठ्यते रधादौ पठ्यते क्षम्यताम् सहधातुः तकारादौ विकल्पः नाम सहधातोः विषये तकारादिप्रत्यये परे विकल्पेन इडागमो भवति इत्युक्तम्। अतः तत्र इडागमविकल्पः उक्तः इति कृत्वा सर्वात्मना अनित्वा न वा इति संशयः जायते इति कृत्वा सः संशयसहितः धातुः। एवं मोधातुरपि नाम रथादौ पठ्यते इति कृत्वा रथादिभ्यश्च इति सूत्रेण इद्विकल्पः वक्ष्यते। अतः तत्रापि पुनः संशयः नाम विकल्पेन अंशः अस्ति इति कृत्वा मुक्तसंशयः इति तत्र न सङ्गच्छते। अनन्तरं रिहधातुः लिहधातुश्च धातुः एव न भवतः इति उच्यते अपि उच्यते। प्रथमं तत्र सहेः विकल्पः तकारादौ मुहिरपि रथादौ पठ्यते तेन तौ ससंशयौ सविकल्पौ इतरौ तु धातुषु न पठ्येते। नाम रिहधातुः लुहधातुश्च धातुपाठे न पठ्येते कैश्चित् अभ्युपगम्यते इति स्वरूपेणैव ससंशयौ पाणिनीयादि धातुपाठेषु न सन्ति। नाम इमौ धातुरस्तः परन्तु कैश्चित् इमौ धातु इति मन्येते। अतः एतयोः विषये शङ्का अस्ति। एवञ्च कृत्वा संशयं विना इमे अष्टौ धातवः अनिटः धातवः हकारान्तेषु संशयेन साकम् इमे अष्टौ एवं चत्वारः द्वादशधातवः अनिट् धातवः इति अत्र पक्षभेदं स्वीकृत्य एतैः प्रदर्शितम्। अनन्तरं शकारान्तानां विषये उच्यते। दिशि एवं दिशि दृशि दंशि मथो वृषि स्पृशि ऋषि ऋषि क्रोशति अष्टमं दिशं लिशञ्च शान्तानिटः पुराणगाः पठन्ति पाठेषु दशैव नेतरान्। दशधातवः शान्तेषु अनिटः धातवः इति पठन्ति इतरान् धातून् न पठन्ति। इमे दशधातवः अनिटः धातवः शकारान्तेषु देष्टा द्रष्टा दंष्टा आभ्रष्टा आमर्ष्टा स्पर्ष्टा स्पृष्टा स्पर्ष्टा ऋतुपदानाम् उदात्तोपदेशानां वृजि दृशि वचयित्वा अन्धार्थस्य च द्विपदस्य च इति रमागम विकल्पः। एवं रमागमः उच्यते अन्धार्थस्य च द्विपदस्य अन्तरस्य सूत्रेण रमागमः भवति तर्हि रूपद्वयं भवति स्पष्टा स्पष्टा इत्यत्र स्पष्टा स्पष्टा रूपद्वयं तस्य विवरणम् उच्यते। अनन्तरं रेष्टा रोष्टा क्रोष्टा प्रवेष्टा लोष्टा एतावत्पर्यन्तं दश शान्ताः धातवः प्रोक्ताः। अनन्तरं धान्ताः धातवः उच्यन्ते। धान्ताः धातवः धृतिः सराधिः युधि बन्धि साधयः कृधि क्षुधि शुद्ध्यति बुध्यति व्यथिः इमे तु धान्ताः दश ये नितो मतास्ततः परं सिद्ध्यतिरेव नेतरे। एकादश धातवः धान्ताः अनिटः भवन्ति। एते प्रथमं दश उक्ताः अनन्तरं सिद्ध्यति इति सिद्धधातुः नाम दैवादिकः सिद्धधातुः पुनः उक्तः अनिट् धातुः। विदुधातुः सराधिः राधिधातुः अग्रे उच्यते नाम व्याख्याने रोद्धा राद्धा योद्धा बन्धा साद्धा क्रोद्धा शोद्धा शोद्धा बोद्धा व्यर्था सेद्धा बुद्धिति सिद्ध्यत्योः शनानिद्वेषात् न्याय्यविकरणयोः बुद्ध्यसिद्ध्यो इति भवत्येव।
एवं यत्र यन् इति विकरणप्रत्ययः पठ्यते तदा तत्तद्गणीयः धातुरेव दृश्यते। इदानीं धातधातूनां विषये शुच्यति दुध्यति इति उभयमपि श्यनानिर्दिष्टमिति कृत्वा दैवादिकधात्वोरेव ग्रहणं। दैवादिकधातु इमौ अनितो भवतः, अदैवादिकधातुः सेट् भवति। एवं सिद्ध्यति इति धातुरपि दैवादिकः धातुः अनिट्, अदैवादिकः धातुः सेट् इति लभ्यते। अतः बोधिता सेधिता इत्यपि सिद्ध्यति। निष्ठायामपि प्रच्छेदाभावात् बुधितं सिद्धितम् इत्येव भवति। निष्ठायामपि अत्रैव नाम निष्ठाप्रत्ययेपि क्रीडाकरणः भवत्येव निषेधाभावात्। अनन्तरं सुषि पिषि इति पुनः शादि धातूनां विचारः क्रियते। सुषिधातुः पिषधातुः सुषिधातुः पुषधातुः तिषधातुः विषधातुः स्लिषधातुः तुषधातुः दुषधातुः द्विषधातुः इमे धातवः शान्तेषु अनिटः धातवः। मूर्धन्यषकारान्तेषु धातुषु इमे अनिटः धातवः। एवं कृषधातुः कर्षधातुश्च उभयमपि द्वादशधातवः। प्रथमम् एकः धातुः, अनन्तरं द्वौ धातुः, अनन्तरं त्रयः धातवः, अनन्तरं षड् धातवः, अनन्तरम् अष्टौ, अनन्तरं दश, अनन्तरम् एकादश, इदानीं 12। क्रमः ज्ञातः खलु। इदानीं वर्णक्रमः अत्र न पाल्यते, परन्तु सङ्ख्याक्रमः अत्र स्वीक्रियते। सङ्ख्याक्रमेण इदानीं शान्तेषु इमे 12 धातवः अनिटः धातवः। एतान् 12 धातून् विहाय अन्ये धातवः सेट् धातवः इति श्रेष्ठा पेष्टा सोष्टा पोष्टा त्वेष्टा वेष्टा श्लेष्टा तोष्टा दोष्टा द्वेष्टा क्रष्टा कर्ष्टा कृषेः तौदारिकस्य भौवादिकस्य च कृषि करिष्यति इति निर्देशः। अनन्तरं पकारान्तधातूनां विचारः क्रियते। पान्तधातवः कति इति 13 12 सम्पन्नम्। इदानीं 13 धातवः पान्तेषु। इदानीं प्रोष्टा क्रोष्टा वा इति विचारः नास्ति। प्रोष्टा इत्यपि इदानीम् अस्ति वा न वा इति विचारः पूर्वम्। पान्तेषु 13 धातवः अनिटः। 13 धातवः अत्र पठिताः। तर्पि तिपि इत्यादि धातुः वयम् इमान् अग्रिमकक्षायां पश्यामः। वस्तुतः अस्माभिः काशिकां बोधं दृश्यते। इदानीम् अत्र विचाराः सन्ति। आदौ सूत्राध्ययनेन एव महान् विचारः अस्माभिः केवलं मूलमाश्रित्य कृतः। इदानीं पदमञ्जर्यार्थम् आश्रित्य वयम् अग्रिमकक्षायां परिपूर्णं कर्तुं शक्नुमः। किञ्चित् वयं प्रथमं काशिका मूलमेकवारं परिसमापयामः, तर्हि तदनन्तरं न्यासं पदमञ्जरीं च अनायासेन कर्तुं शक्नुमः। काशिकामूले एव महान् विचारः अस्ति, दीर्घः विचारः। एतावत्पर्यन्तं तेषां प्रश्नः अस्ति चेत् प्रष्टुं शक्यते, अन्यथा वयम् अग्रिमकक्षायां गमिष्यामः। अग्रिमकक्षायाम् इदं काशिकामूलं परिसमाप्य न्यासः पदमञ्जरी च दृश्यते। वस्तुतः इमाः कारिकाः माधवादिधातुभ्यः कस्माच्चित् प्राप्ताः इति मन्ये। भाष्ये अर्थसूत्रभाष्ये न सन्ति। अस्य मूलं पुनः वाक्यपदीयं स्यात् अथवा किञ्चित् माधवीधातुः इत्यादि किमपि स्यात्, वयं न जानीमः। एवम् अस्तु, वयम् अग्रिमकक्षायां मेलिष्यामः। नमो namaste.
ఇది క్యాప్ నేను నేను దాన్ని పట్టుకుంటా అవన్నీ ఉదయం లేచి చూసి రాసుకో. రాసినాక వచ్చి రాసుకో.